नमो नमः। अहं विश्रित वर्माणः। अहं मम्मटस्य काव्यप्रकाशस्य काव्यप्रयोजनम् इति विषये किञ्चित् वक्तुम् इच्छामि। आचार्य मम्मटः आलङ्कारिकशास्त्रेषु अग्रगण्यः आसीत्। आचार्य भरत आरब्ध ये आलङ्कारिकाः आसन् ते स ग्रन्थेषु काव्यप्रयोजनम् इति विषये तेषां ग्रन्थे लिखितवन्तः। आचार्य मम्मटः अपि तस्य काव्यप्रकाशग्रन्थे काव्यप्रयोजनम् इति विषये लिखितं। किं लिखितं? काव्यं यशस्य अर्थकृते व्यवहारविदे शिवेत रक्षतये शब्दः परनिवृत्तये कान्तसंहितय उपदेशुरुजे। अहमिदानीं काव्यस्य प्रयोजनं फलकमध्ये लिखामि। किमस्ति? काव्यं विशेषे किमस्ति? काव्यं यशस्य अर्थकृते व्यवहारविदे शिवेत रक्षतये शब्दः परनिवृत्तये कान्तसंहितय उपदेशुरुजे। अत्र षट् प्रयोजनानि विषये मम्मटः उक्तवान्। प्रथमं किमस्ति? जासः। प्रथममस्ति जासः। मम्मटः उदाहरणरूपेण किम् उक्तवान्? कालिदासादि नामेव जासः। कालिदास, भारवी, मागधादयः तेषां काव्यरचनाद्वारा यशप्राप्तिः अभवन्। इदानीं काले अपि ये कवयः सरस मधुर माध्यमेन काव्यरचना कृतवन्तः ते अपि यशप्राप्तिः भवति। अनन्तरं भवति अर्थः। अर्थः भवति काव्यप्रयोजनस्य द्वितीयप्रयोजनम् अर्थः। काव्यरचनाद्वारा अपि अर्थः प्राप्तिः भवति। यथा मम्मटः उक्तवान् किं? श्रीहर्षादे धावकादे नामेव धनम्। धावकादयः कवयः हर्षादिभिः निपैः प्रभुतं धनं प्राप्तवन्तः। कवेः रचना यदि प्रशंसनीया भवति तदा सर्वकारेण विभिन्नेभ्यो संसारेभ्यः अपि ते पुरस्कृताः धनयुक्ताः भवन्ति। अनन्तरं भवति व्यवहारज्ञानम्। काव्यप्रयोजनस्य तृतीयं भवति व्यवहारज्ञानम्। उदाहरणरूपेण किम् उक्तवान् मम्मटः? राजादि रथचिताचार परिज्ञानम्। अर्थात् काव्यरचनाद्वारा व्यवहारज्ञानमपि भवति। किं भवति? काव्येषु बहूनि पत्राणि भवति। तत्पत्राणां मध्ये उत्तमपत्रापि भवति। तत्र किं प्रकारेण व्यवहार करणीयम् इति काव्यपठनेन अस्माकं ज्ञातुं शक्नोति।
वयं ज्ञातुं शक्नुमः उत्तमपाठकः किं भवति वा कथं भवति, व्यवहारः कथं करणीयम् इति विषयं वयं काव्यात् प्राप्नुमः। अनन्तरं चतुर्थं भवति शिवेत रक्षतये। शिवेत रक्षतये शिवेत् इत्युक्ते शिवं, शिवम् इत्युक्ते मङ्गलम्। शिवम् इत्युक्ते किं मङ्गलम्। इतरम् इतरम् इत्युक्ते भिन्नम्। किं जातं, शिवम् इत्युक्ते मङ्गलम्, इतरम् इत्युक्ते भिन्नं, शिवेतर रक्षतये अर्थात् अमङ्गलनाशार्थम् काव्यं भवति। यथा किं भवति, देवीविषयकसूक्तायाः वा स्तोत्र काव्यानां पठनेन वा लेखनेन किं भवति, अमङ्गल विनाशः भवति। यथा मम्मटः तस्य काव्यप्रकाशे ग्रन्थे उक्तवान्, मयूरादीनां विषये तत्र लिखितमस्ति, मयूरकवि सूर्यशतक इति लेखने कुष्ठरोगात् निवृत्तः जातम्। अर्थात् अमङ्गलनाशमपि काव्यस्य एकं प्रयोजनं भवति। शब्दपरनिवृत्तये अनन्तरं भवति पञ्चमप्रयोजनं भवति शब्दपरनिवृत्तये। शब्दपरनिवृत्तिः सकलप्रयोजनस्य अत्र सकलप्रयोजनस्य मौलिकभूतं भवति शब्दः परनिवृत्तिः। मम्मटः किम् उक्तवान्, सकलप्रयोजनमौलिकभूतं समन्त्रमेव रसच्छदं समुद्भूतं विगलितं विद्यान्तरम् आनन्दम्। सकलप्रयोजनस्य मौलिकभूतं भवति शब्दपरनिवृत्तिः। आनन्दप्राप्त्यर्थम् एव भवति काव्यस्य प्रयोजनस्य प्रधानं प्रयोजनम्। अनन्तरं भवति कान्तसंहितया उपदेशः। वा केवलम् उपदेशः त्रिविधः भवति। सुहृत् समृतं, बहु समृतम् इति च कान्तसंहितम्। कान्तसंहितम् उपदेश काव्ये एव भवति। पत्युः यथा उपदेशं ददाति तथा काव्यमपि अस्माकम् उपदेशं ददाति। एवं प्रकारेण मम्मटः तस्य काव्यप्रकाशग्रन्थे काव्यस्य प्रयोजनमिति विषये उक्तवान्। धन्यवादः।